कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय। नमोरते भगवते श्रीमते पवित्रतल्यनचती सा तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै विष्णप्यामि सुजन्माप्ताञ्जनान् सर्वार्थसिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वा। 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 सकल भुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्य दुष्मारामिन्द्रा प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं सुगन्धित बपु विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं स्वेदरहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं मलमूत्रहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं हितमित वचन सहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं अतुलबल विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं श्वेतरक्त विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं अष्टाधिक सहत लक्षण विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं समचतुः विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं वज्रविषम नारसहनन विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं स्वेच्छता विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं आकाश गमन विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं चतुर्मुख विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं दयादृष्टि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं उपसर्गरहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं कबलाहार रहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं संपूर्ण कला विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं नक्केश वृद्धिरहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमर अपलक दृष्टि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं छायारहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं सर्वभाषा विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं मैत्री भाव विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं दिशा निर्मलता विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं निर्मल आकाश विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं सर्व ऋतु फलित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं निर्मल भूमि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं स्वर्ण कमल विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं सुगंधित पवन विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं जय ध्वनि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं गंधोदक वृष्टि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं कंटक भूरहित विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं पंच आश्चर्य विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं धर्म चक्र विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं अष्टमंगल विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। युक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं सिंहासन विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं चतुष्षष्टि चामर विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय जलिनि नमः। स्वामते स्वाहा। ॐ ह्रीमरं छत्रत्र विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं धुन्धुभि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते स्वाहा। ॐ ह्रीमरं पुष्पवृष्टि विशेषणयुक्त श्री मनीष्वित जिनेन्द्राय नमः। जलिनि स्वामते। सलामति स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम अवधि ज्ञान बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम मन प्रज्ञान बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम केवल ज्ञान बुद्धि ऋद्धि युक्त श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम बीज बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम कोष्ठ बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम पदानुषाणि बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दूर स्वादित्य बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दूर श्रवणत्व बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दस पूर्वित बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम चतुर्दश पूर्वित बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय। ओम ह्रीं अरम प्रज्ञा श्रवण बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम प्रत्येक बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम बाधित बुद्धि उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अणिमा विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं महिमा विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं लघिमा विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति ओम स्वाहा। ह्रीं गरिमा विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम प्राप्ति विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम पराक्रम विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। नाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम भाषित्व विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अप्रतिघात विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम कामरूप विक्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम नवस्थलगामी चारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम जल चारण क्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम जंघाचारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम फल पुष्पत्र चारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम अग्निधूम चारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम मेघधारा चारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम तंतु चारण उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम ज्योतिष चारण क्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम मरुच्चारण क्रिया उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम उग्र तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम दीप्त तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम तप्त तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम महातप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम घोर तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम घोर पराक्रम तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तप उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम मनवचन काय त्रियोग बल उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम अमर्ष औषध उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। ओम ह्रीं अरम छैल औषध उद्योग श्री मनीश्वतनाथ जिनेन्द्राय जलम नमः। सलामति स्वाहा। इंद्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम दृष्टि विसृद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम क्षीर स्राविरसिद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम मधुस्राविरसिद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम अमृत स्राविरसिद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम सर्पी स्राविरसिद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ओम ह्रीं अरम अक्षेण महानसृद्योग श्री मनीश्वतनाथ जिनेन्द्राय नमः। जलम सलामति स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचय पाचय। ॐ नमो अरं झं झीं छीं हं शा झं वं ह्रा या शा छां छीं छूं छे छै छौं छों छं छा छीं ह्रां ह्रीं ह्रों ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो ऋति भगवते श्रीमते ठाठा। श्रावक श्रेष्ठ श्रीमान सुभाष जी, श्रीमती इंदु जी, सुनील जी, श्रीमती आशा जी, राजू, श्रीमती रीता जी, उज्जवल जी, आयुषी जी, अंकुर जी, स्मिता जी, यश जी, पलक जी, भव्य जी, पायल जी, ओजस जी, जिताक्ष जी, कबीर से समस्त रारा परिवार डाल्टनगंज के लिए सुख शांति समृद्धि आरोग्यता की मंगल मनोकामना। श्रावक श्रेष्ठ संजय जी, श्रीमती रेखा जी, ऋतिक जी, विशाखा जी, विवाह कल्याण का बहुत बहुत मंगल शुभकामना। परिवार गृहस्थ में मंगलमय शुभकामना, सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना। पाटनी परिवार सिलापाड़ आसाम निवासना श्रेष्ठ सुनील कुमार जी, श्रीमती प्रीति जी, विनोद जी, मंजू जी, सुप्रिया जी, गर्भस्थित सुरक्षा विपुल जी, सजल जी, विभूति जी, संबीबी जी, संग निश्चल जी, नरसिंहपुर परिवार के लिए मंगल शुभकामना। श्रेष्ठ दीपक जी, श्रीमती निशा जी, वैभव जी, ग्लोरी जी, निक्षित जी, सुशीला जी, खुशहाली जी, धीर जी, रारा परिवार किशनगढ़ बहुत बहुत मंगलमय शुभकामना। पूरे रारा परिवार के लिए शुभकामना। श्रेष्ठ विजय जी, पुष्पा जी, अभिषेक जी, आशमा जी, सानवी जी, अनामिका जी, अभिजीत जी, काला परिवार किशनगढ़ के लिए शुभकामना। श्रेष्ठ श्रीमान निहित जैन के लिए बहुत शुभकामना। श्रीमान राकेश जी, श्रीमती गीता जी, निधि जी, रोहित जी जैन दिल्ली परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ अरुण जी, श्रीमती सुधा जी, निर्मल जी, शिल्पी जी, अजय जी, सालू जी, कुशाक जी, कनिष्का जी, ग्रंथ जी, आगरा परिवार शुभकामना। श्रेष्ठ पंकज जी, दीपा जी, स्वाता वर्ता, अर्पित जी, आद्या जी, सीएमएस सफल देते इंदौर के लिए बहुत बहुत मंगल शुभकामना। हरीश जी, श्रीमती पूजा जी, मयंक जी, जानवी जी, उन्नेरिया परिवार कृष्णनगर के लिए बहुत बहुत शुभकामना। श्रेष्ठ संदीप जी, श्रीमती अभिलाषा जी, श्रीमती मातेश्वरी सुधारानी जी, सतीश जी, ऋचा जी, खुशी जी, परी जी, तरु जी, तन्य तन्वी जी, मोदी परिवार दमोही के लिए शुभकामना। श्रेष्ठ श्रीमान शशि जी, देविका जी, जयती जी, सुमेंद्र जी, ध्रुव जी, नमन जी, भोपाल परिवार के लिए बहुत बहुत मंगल शुभकामना। पृथ्वी जैन पत्नी वीरेंद्र कुमार जी, रिया जी, नेहांसी जी, भव्य जी जैन वाशवाड़ा खानुकौनी निवासना, अखिल जी, अबिरल जी, आशिका जी, निधि जानंत जी, अभिचल जी, जमुरिया परिवार ललित नसीराबाद निवासना, कमल जी, प्रियंका जी, प्रेक्षा जी, लक्ष्य जी, मुजफ्फरनगर परिवार के लिए शुभकामना। श्रेष्ठी कौशल्या देव जी, विजय के जन्मदिन की बहुत बहुत शुभकामना। सीमा जी, आनंद कुमार जी, संजना जी, आनंद कुमार जी, जैनंजलि, जय जी, आदिश जी, नेहरा वाला परिवार मालवन आगार निवासना, चंद्रसेन जी जैन आरोग्यार्थम श्री श्री अस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु सह एवं अस्माकं कार्यसिद्ध्यार्थं सर्वमार्थं श्रीमद् भगवत अर सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं शांतिधार श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परसर्गा प्रसन्तु नः। ओम वृषवादा श्री वर्धमान पर्यंत चतुर्विंशति अरंत भगवंता सर्वज्ञ परमंगल नाम दया समस्त शांत्यारा परिवारी मित्र च सिद्धिं तन्वन्तु सद्धर्मगारी मित्र च सिद्धिं प्रच्छन्तु नः। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नातरूपाय दिव्य तेजमूर्ताय प्रभा मंडल मंडिताय द्वादश गण सहित अनंत चतुष्टय सहिताय समवसरण केवल ज्ञान लक्ष्य सुविधा अष्टद दूसरा षट चत्वार गण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमयी व्याप्त अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मणे भृतफला मंडल मंडिताय ऋषि हारिका श्रावक श्राविका प्रमुख चतुर संघ उपसर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकम श्रावक श्रेष्ठ श्रीमान सुभाष जी, इंदु जी, सुनील जी, आशा जी, राजू जी, रीता जी, उज्जवल जी, आयुषी जी, अंकुर जी, स्मिता जी, यश जी, पलक जी, भव्य जी, पायल जी, ओजा जी, जिताक जी, कबीर जी, धारा परिवार डाल्टनगंज के लिए सुख शांति समृद्धि आरोग्यता की मंगल कामना। श्रेष्ठ संजय जी, श्रीमती रेखा जी, ऋतिक जी, विशाखा जी, विवाह की बहुत बहुत मंगलमय शुभकामना। पाटनी परिवार सिलापड़ आसाम के लिए पूरे सुख शांति समृद्धि आरोग्यता की मंगलमय कामना। सुनील कुमार जी, श्रीमती प्रीति जी, विनोद जी, मंजू जी, सुप्रिया जी, गर्भश्री सुरक्षार्थम विपुल जी, सजल जी, विभूति संबीर जी, निशंक जी, निश्चल जी, नरसिंहपुर परिवार शुभकामना। श्रेष्ठ दीपक जी, निशा जी, वैभव जी, गैलरी जी, श्री जी, खुशहाली जी, धीर जी, लाला परिवार किशनगढ़ के लिए शुभकामना। विजय जी, पुष्पा जी, अभिषेक जी, यशमा जी, सानवी जी, अनामिका जी, अभिजीत जी, सुगाला परिवार किशनगढ़ के लिए शुभकामना। श्रेष्ठ शशि जी, देविका जी, जयती जी, सुमेंद्र जी, ध्रुव जी, नमन जी, भोपाल परिवार के लिए मंगल शुभकामना। निहित जी जैन, दादाजी श्री राकेश, दादी जी, गीता जी, माता जी, निधि जी, पिता रोहित जी जैन, समस्त परिवार दिल्ली के लिए मंगल शुभकामना। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार के लिए मंगल शुभकामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो श्री जन अभिषेक अस्माकं सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दुष्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न प्रणाशनाय सर्वगपुत विनाशनाय सर्वपर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम राम ह्रीं ह्रूं रघुरास्य अवस नमः। मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामं रतिकामं बलिकामं क्रोधं पापं वैरं च अग्निवायु भयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं राजभयं चोरदुष्टभयं सर्वसिंहादिभयं भयं व्याधि डामरं च सर्वपरमन्त्रं आत्मघातं परघातं च शूल रोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कण्ठरोगं फंगस रोग कैंसर रोग लंपी रोग समस्त रोगं च संदर्भारे रजस्सु गो महिष्मारे सर्वासिधान विचतो गोल पत्र पुष्प फलमारे अष्टमारे क्रूर वताल साकनी डाकनी भयाने योधनियम मोहनियम सर्वासमारे। अस्माकं श्रावक श्रेष्ठ संजय जी, श्रीमती रेखा जी, ऋतिक जी, विशाखा जी, ऋतिक विशाखा विवाह की मंगलमय शुभकामना पाटनी परिवार सिलापाड़ आश्रम के लिए श्रीमान सुभाष जी, इंदु जी, सुनील जी, आशा जी, राजीव जी, रीता जी, उज्जवल जी, आयुष जी, अंकुर जी, स्मिता जी, यश जी, पलक जी, भव्य जी, पायल जी, ओजा जी, देताक जी, कबीर जी, रारा परिवार डाल्टनगंज के लिए बहुत बहुत मंगल कामना श्रीमान सुनील जी, श्रीमती प्रीति जी, विनोद जी, मंजू जी, गर्भ जी, सुप्रिया के लिए मंगल विपुल जी, संजय विभूति, संदीप जी, निशंक जी, निश्चल जी, नरसिंह परिवार शुभकामना श्रेष्ठ दीपक जी, निशा जी, वैभव जी, गैलरी जी, निक्षय जी, खुशहाली जी, धीर जी, दारा परिवार कृष्ण विजय जी, पुष्पा जी, अभिषेक जी, अश्मा जी, सानवी जी, अनामिका जी, अभिजीत जी, कला परिवार कृष्ण शुभकाम श्रेष्ठी सीमा शशि जी, देविका जी, जयती जी, सुमन जी, ध्रुव जी, नमन जी, भोपाल परिवार शुभकाम श्रेणी निहित जैन, राकेश जी, गीता जी, निधि जी, रोहित जी, दिल्ली परिवार के लिए मंगलमय शुभकामना श्रेष्ठी पंकज जी, दीपा जी, स्वातावर्त, अर्पित जी, आद्य जी, सीएम सफलता की शुभकामना अरुण जी, श्रीमती सुधा जी, निर्मल जी, शिल्पी जी, अजय जी, शालू जी, कुशाक जी, गणेश गारंत जी, आगरा परिवार के लिए मंगलमय शुभकामना श्रेष्ठ हरीश जी, श्रीमती पूजा जी, मयंक जी, जानवी जी और नेरिया परिवार किशनगढ़ की शुभकामना श्रेष्ठ संदीप जी, श्रीमती अभिलाषी जी, माते श्री सुधारानी जी, सतीश जी, ऋचा जी, खुशी जी, परी जी, तरु जी, ताने तन्वी जी, मोदी परिवार दमोही के लिए मंगलमय शुभकामना अशुभ करजन दुखानी, अशुभ करजन दुखानी, अशुभ करजन दुखानी, कथान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भिन्न नह सिंगम निक दोषान सर अष्टकली नाम जनित विस्मयानि सर स्थावर जंगम ऋषिक सर्पादि कृदोषान सर सिंह कृत दोषान शत्रुमाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं असभ्य श्री दिगंबर जन ज्ञानोदय चित नारियल से परिशुद्धार्थम जगत परिशुद्धार्थम समर्थ निर्वाणकान सर्व संपन्नार्थम चक्रम विक्रम सत्य तेज बल सौर शांति पूरे पूरे सर जीवानंद सर जनानंद सर अभ्यानंद गोकुलानंद राजानंद रामनगर खेट करवट पट्टा पत्तनूर सम्मानंद सर्वानंदनम यस्सुखं त्रिश्लोकेषु व्याधिवृषं वर्धम् अभ्यं चरं सस्यस्तु विधेयते श्री शांतिरस्तु जयस्तु उत्तम आरोग्यमस्तु समस्ताधार परिवार मंगलमस्तु पुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्यानि सदा सन्तु सद्धर्म श्रीवलायु आरोग्यैश्वर अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं अरमस्य अर्चना विद्येन वृन्तानं रम सब शांतिं कुरु कुरु स्वाहा। माहिर बिल्लु बिल्ला सम सकल सुख पंप धीरम वीरम शरीरम निरुपमा मुनिचित कीर्तिम सिद्धिम वृद्धिम समृद्धि प्रत्यंतु दुच्चै प्रतापम कांतिम शांति समाधि वृत्तता जगत्माम उत्पाम शांतिधारा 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 संपूजकानां प्रतिपालकनमितीन्द्र समान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवत जिनेन्द्र करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।